संकटमोचन हनुमानाष्टकम्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणं। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रस्सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहिताखिलराक्षसाः। श्रीरामहृदयानन्द विपत्तौ शरणं तव। लक्ष्मणे निहते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ताशक्तिं प्रकटीं कुरु। येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना। यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु। रुद्रावतारभक्तार्थी विमोचन महाभुज कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम्। इत्यष्टकं हनुमतः यः पठे श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम्। ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छ्रीघ्रं नरो मुच्येत सङ्कटात्। त्रिवारं पठेन्नाच्छ्रीघ्रं नरो मुच्येत सङ्कटात्। श्रीगोस्वामी तुलसीदास विरचितं श्री हनुमानाष्टकम्। जय जय श्री हनुमानार्पणमस्तु। श्री हनुमद्रक्षाय स्तोत्रम्। वामे करे वैरिभिदं वहन्तं शैलं परे सिंहलहारटङ्कं ददानमच्चाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं। पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम्। उद्यदादित्यसङ्काशमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम्। अभयं वरदं दोर्भ्यां कलये मारुतात्मजम्। वामहस्ते महाकृच्छ्रदशास्य करमर्दनम् उद्यद्वेक्षणकोदण्डं हनूमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे। श्री हनुमद्रक्षा स्तोत्रं सम्पूर्णम्। श्री हनुमत्स्वरमाला स्तोत्रम्। अञ्जनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। इङ्गितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ईश्वरस्यांशसम्भूतम् ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऊरुवेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋक्शाखाध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋकाराद्यक्षरोत्पत्तिज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋल् इत्यादिवर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऐक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये।
ओषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये नमामि रामदूतं तं सर्वकार्यार्थसिद्धये श्रीहनुमत्स्वरमाला स्तोत्रं सम्पूर्णम् सङ्कटमोचन हनुमानाष्टकं ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रस्सहायो मां किं करिष्यत्युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहिताखिलराक्षसाः श्रीरामहृदयानन्दविपत्तौ शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ताशक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतारभक्तार्ति विमोचनमहाभुज कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठे श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छ्रीघ्रं नरो मुच्येत सङ्कटात् त्रिवारं पठेन्नाच्छ्रीघ्रं नरो मुच्येत सङ्कटात् श्रीगोस्वामी तुलसीदास विरचितं श्रीहनुमानाष्टकं जय जय श्री हनुमानार्पणमस्तु। श्रीहनुमद्रक्षाय स्तोत्रम् वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्चाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ्रदशास्य करमर्दनम् उद्यद्वेक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे। श्रीहनुमद्रक्षा स्तोत्रं सम्पूर्णम्। श्रीहनुमत्स्वरमाला स्तोत्रम् अञ्जनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इङ्गितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरस्यांशसम्भूतम् ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऊरुवेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्तिज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये
ऋल् इत्यादि वर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऐक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ओषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये नमामि रामदूतं तं सर्वकार्यार्थसिद्धये श्रीहनुमत्स्वरमाला स्तोत्रं सम्पूर्णम् सङ्कटमोचन हनुमानाष्टकं ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रस्सहायो मां किं करिष्यत्युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहिताखिलराक्षसाः श्रीरामहृदयानन्दविपत्तौ शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ताशक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतारभक्तार्थी विमोचनमहाभुज कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठे श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छ्रीघ्रं नरो मुच्येत सङ्कटात् त्रिवारं पठेन्नाच्छ्रीघ्रं नरो मुच्येत सङ्कटात् श्रीगोस्वामी तुलसीदास विरचितं श्रीहनुमानाष्टकं जय जय श्री हनुमानार्पणमस्तु। श्रीहनुमद्रक्षाय स्तोत्रम् वामे करे वैरिभिदं वहन्तं शैलं परे सिंहलहारटङ्कं ददानमच्चाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ्रदशास्य करमर्दनम् उद्यद्वेक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे। श्रीहनुमद्रक्षा स्तोत्रं सम्पूर्णम्। श्रीहनुमत्स्वरमाला स्तोत्रम् अञ्जनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इङ्गितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरस्यांशसम्भूतम् ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये
ऊरुवेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तं ऋग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्तिज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋल् इत्यादि वर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऐक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ओषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये नमामि रामदूतं तं सर्वकार्यार्थसिद्धये श्रीहनुमत्स्वरमाला स्तोत्रं सम्पूर्णम् सङ्कटमोचन हनुमानाष्टकं ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रस्सहायो मां किं करिष्यत्युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहिताखिलराक्षसाः श्रीरामहृदयानन्दविपत्तौ शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ताशक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतारभक्तार्ति विमोचन महाभुज कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठे श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छ्रीघ्रं नरो मुच्येत सङ्कटात् त्रिवारं पठेन्नाच्छ्रीघ्रं नरो मुच्येत सङ्कटात् श्रीगोस्वामी तुलसीदास विरचितं श्रीहनुमानाष्टकं जय जय श्री हनुमानार्पणमस्तु। श्रीहनुमद्रक्षाय स्तोत्रम् वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्चाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ्रदशास्य करमर्दनम् उद्यद्वेक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे। श्रीहनुमद्रक्षा स्तोत्रं सम्पूर्णम्। श्रीहनुमत्स्वरमाला स्तोत्रम् अञ्जनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं
नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इंगितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरस्यांशसम्भूतम् ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऊरुवेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्तिज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋल् इत्यादिवर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऐक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ओषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये नमामि रामदूतं तं सर्वकार्यार्थसिद्धये श्रीहनुमत्स्वरमाला स्तोत्रं सम्पूर्णम् संकटमोचन हनुमानाष्टकं ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रस्सहायो मां किं करिष्यत्युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहिताखिलराक्षसाः श्रीरामहृदयानन्दविपत्तौ शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ताशक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतारभक्तार्थी विमोचनमहाभुज कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठे श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छ्रीघ्रं नरो मुच्येत सङ्कटात् त्रिवारं पठेन्नाच्छ्रीघ्रं नरो मुच्येत सङ्कटात् श्रीगोस्वामी तुलसीदास विरचितं श्रीहनुमानाष्टकं जय जय श्री हनुमानार्पणमस्तु। श्रीहनुमद्रक्षाय स्तोत्रम् वामे करे वैरिभिदं वहन्तं शैलं परे सिंहलहारटङ्कं ददानमच्चाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ्रदशास्य करमर्दनम् उद्यद्वेक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं
कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे। श्रीहनुमद्रक्षास्तोत्रं सम्पूर्णम्। श्रीहनुमत्स्वरमालास्तोत्रम्। अञ्जनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। इङ्गितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ईश्वरस्यांशसम्भूतम् ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऊरुवेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋक्शाखाध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋकाराद्यक्षरोत्पत्तिज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋल् इत्यादिवर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऐक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ओषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। श्रीहनुमत्स्वरमालास्तोत्रं सम्पूर्णम्। सङ्कटमोचन हनुमानाष्टकं ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणं। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रस्सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहिताखिलराक्षसाः श्रीरामहृदयानन्दविपत्तौ शरणं तव। लक्ष्मणे निहते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ताशक्तिं प्रकटीं कुरु। येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना। यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु। रुद्रावतारभक्तार्ति विमोचन महाभुज कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम्। इत्यष्टकं हनुमतः यः पठे श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम्। ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छ्रीघ्रं नरो मुच्येत सङ्कटात्। त्रिवारं पठेन्नाच्छ्रीघ्रं नरो मुच्येत सङ्कटात्। श्रीगोस्वामी तुलसीदास विरचितं श्रीहनुमानाष्टकं। जय जय श्री हनुमानार्पणमस्तु। श्रीहनुमद्रक्षास्तोत्रम्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्चाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम्। पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम्। उद्यदादित्यसङ्काशमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं
श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ्रदशास्य करमर्दनम् उद्यद्वेक्षणकोदण्डं हनूमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे। श्रीहनुमद्रक्षास्तोत्रं सम्पूर्णम्। श्रीहनुमत्स्वरमालास्तोत्रम्। अञ्जनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इङ्गितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरस्यांशसम्भूतम् ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऊरुवेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्तिज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋल् इत्यादिवर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऐक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ओषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। श्रीहनुमत्स्वरमालास्तोत्रं सम्पूर्णम्। सङ्कटमोचन हनुमानाष्टकम्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रस्सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहिताखिलराक्षसाः श्रीरामहृदयानन्दविपत्तौ शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ताशक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतारभक्तार्थी विमोचन महाभुज कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठे श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम् ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छ्रीघ्रं नरो मुच्येत सङ्कटात् त्रिवारं पठेन्नाच्छ्रीघ्रं नरो मुच्येत सङ्कटात्। श्रीगोस्वामी तुलसीदास विरचितं श्रीहनुमानाष्टकम्। जय जय श्री हनुमानार्पणमस्तु। श्रीहनुमद्रक्षास्तोत्रम्। वामे करे वैरिभिदं वहन्तं शैलं परे सिंहलहारटङ्कं ददानमच्चाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम्।
पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ्रदशास्य करमर्दनम् उद्यद्वेक्षणकोदण्डं हनूमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे। श्रीहनुमद्रक्षास्तोत्रं सम्पूर्णम्। श्रीहनुमत्स्वरमालास्तोत्रम्। अञ्जनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इङ्गितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरस्यांशसम्भूतम् ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऊरुवेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्तिज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋल् इत्यादिवर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऐक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ओषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। श्रीहनुमत्स्वरमालास्तोत्रं सम्पूर्णम्। सङ्कटमोचन हनुमानाष्टकं ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रस्सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहिताखिलराक्षसाः श्रीरामहृदयानन्दविपत्तौ शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ताशक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतारभक्तार्ति विमोचन महाभुज कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठे श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम् ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छ्रीघ्रं नरो मुच्येत सङ्कटात् त्रिवारं पठेन्नाच्छ्रीघ्रं नरो मुच्येत सङ्कटात्। श्रीगोस्वामी तुलसीदास विरचितं
श्री हनुमानाष्टकं। जय जय श्री हनुमानार्पणमस्तु। श्री हनुमद्रक्षायै स्तोत्रम्। वामे करे वैरिभिदं वहन्तं शैलं परे सिंहलहारटङ्कं ददानमच्चाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम्। पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम्। उद्यदादित्यसङ्काशमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं। वामहस्ते महाकृच्छ्रदशास्य करमर्दनम् उद्यद्वेक्षणकोदण्डं हनूमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे। श्री हनुमद्रक्षास्तोत्रं सम्पूर्णम्। श्री हनुमत्स्वरमाला स्तोत्रम्। अञ्जनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। इङ्गितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ईश्वरस्यांशसम्भूतम् ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऊरुवेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋक्शाखाध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋकाराद्यक्षरोत्पत्तिज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋल् इत्यादिवर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऐक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ओषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। श्री हनुमत्स्वरमाला स्तोत्रं सम्पूर्णम्। सङ्कटमोचन हनुमानाष्टकम्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणं। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रस्सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहिताखिलराक्षसाः श्रीरामहृदयानन्दविपत्तौ शरणं तव। लक्ष्मणे निहते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ताशक्तिं प्रकटीं कुरु। येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना। यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु। रुद्रावतारभक्तार्थी विमोचन महाभुज कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम्।
इत्यष्टकं हनुमतः यः पठे श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम्। ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छ्रीघ्रं नरो मुच्येत सङ्कटात्। त्रिवारं पठेन्नाच्छ्रीघ्रं नरो मुच्येत सङ्कटात्। श्री गोस्वामी तुलसीदास विरचितं श्री हनुमानाष्टकम्। जय जय श्री हनुमानार्पणमस्तु। श्री हनुमद्रक्षाय स्तोत्रम्। वामे करे वैरिभिदं वहन्तं शैलं परे सिंहलहारटङ्कम् ददानमच्चाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम्। पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम्। उद्यदादित्यसङ्काशमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम्। वामहस्ते महाकृच्छ्रदशास्य करमर्दनम् उद्यद्वेक्षणकोदण्डं हनूमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे। श्री हनुमद्रक्षा स्तोत्रं सम्पूर्णम्। श्री हनुमत्स्वरमाला स्तोत्रम्। अञ्जनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। इङ्गितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ईश्वरस्यांशसम्भूतम् ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऊरुवेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋक्शाखाध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋकाराद्यक्षरोत्पत्तिज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋल् इत्यादिवर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऐक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ओषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। श्री हनुमत्स्वरमाला स्तोत्रं सम्पूर्णम्। सङ्कटमोचन हनुमानाष्टकम्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणं। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रस्सहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहिताखिलराक्षसाः श्रीरामहृदयानन्दविपत्तौ शरणं तव। लक्ष्मणे निहते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ता शक्तिं प्रकटीं कुरु।
येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तः पुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतारभक्तार्ति विमोचन महाभुज कपिराजप्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठे श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम् ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छ्रीघ्रं नरो मुच्येत सङ्कटात् त्रिवारं पठेन्नाच्छ्रीघ्रं नरो मुच्येत सङ्कटात्। श्री गोस्वामी तुलसीदास विरचितं श्री हनुमानाष्टकं। जय जय श्री हनुमानार्पणमस्तु। श्री हनुमद्रक्षाय स्तोत्रम्। वामे करे वैरिभिदं वहन्तं शैलं परे सिंहलहारटङ्कं ददानमच्चाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ्रदशास्य करमर्दनम् उद्यद्वेक्षणकोदण्डं हनूमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे। श्री हनुमद्रक्षा स्तोत्रं सम्पूर्णम्। श्री हनुमत्स्वरमाला स्तोत्रम्। अञ्जनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इङ्गितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरस्यांशसम्भूतम् ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऊरुवेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्तिज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋल् इत्यादिवर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऐक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ओषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। श्री हनुमत्स्वरमाला स्तोत्रं सम्पूर्णम्।